प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं
भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च
सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्।
द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं, द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपे गणपतिस्तोत्रं शुभिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं, द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते। द्वादशैतानि नामानि त्रिसन्ध्यं ये पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते।
विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेदणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः कुशाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः कुशाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् प्रणम्य शिरसा देवं गौरीपुत्रविनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं य पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते द्वादशैतानि नामानि त्रिसन्ध्यं य पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेदणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः कुशाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः कुशाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् प्रणम्य शिरसा देवं गौरीपुत्रविनायकम् भक्तावासं स्मरे नित्यायुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं य पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते द्वादशैतानि नामानि त्रिसन्ध्यं य पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिश्च जायते विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेदणपतिस्तोत्रं शुभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः
अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः उषाद्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत्